नमो नमः। किं नाम भूपरिधिः किं नाम भूपरिधिः इति विषयम् अधिकृत्य मया अत्र उपस्थितो कि किं नाम भूपरिधि विषये कि भुवो परिडाहमानं भूपरिधिः समीचीनं स तु अक्षांशभेदेन भिन्नं भिन्नं भवति। भूपरिधिः अक्षांशभेदेन भिन्नं भिन्नं भवति, परन्तु सामान्यतया सर्वे विद्वांसः लङ्कादेशस्य भूमध्ये स्थित्वात् तद्देशीयभुवो वृत्तपरिडाहो मध्यमो भूपरिधिः स्वीकुर्वन्ति। सर्वे विद्वांसः लङ्कादेशस्य भूमध्ये स्थित्वात् तद्देशीयो भुवो वृत्तपरिडाहो मध्यमभूपरिधिः स्वीकुर्वन्ति। समीचीनमेव। यद्यपि गोले भूपृष्ठेऽस्मिन् यत्र कुत्रापि मध्यस्थानं भवितुं शक्यते, परन्तु व्यवहारार्थमेकस्य प्रदेशस्य मध्यमस्य कल्पनाया आवश्यकता स्वतन्त्रस्य नियोगान् हर्त्वाच्च दैवज्ञैः भुवास्मिन् स्थानादिनिर्धारणार्थं गणितादि प्रतिपादनार्थंच लंका यमकोटि रोमकपत्तन सिद्ध पुरुषमेरु वडवानश्चेतेषु नवत्यंशान्तीरेषु भूपृष्ठ प्रमुख षड्स्थलेषु लंकैव भूमध्यत्वेन कल्पिताः। प्रसंगेऽस्मिन् लंकादेशीयो अर्थात निरक्षदेशीय परिधि मध्यम भूपरिधि पदेनान्येषां स्थलानां च देशभेदेन स्वस्पष्टभूपरिधिपदेन व्यवह्रियते। स्फुटपरिध्यानयनं मध्यमभूपरिधि वशादेवानुपातेन क्रियते, यत्र सूर्यसिद्धान्ते कि योजनानि शतानि अष्टौ भूकरणो द्विगुणान् तु। भूपरिधि विषये सूर्यसिद्धान्तेन उक्तं कि योजनानि शतान्यष्टौ भूकरणौ द्विगुणानि तु, और तद्वर्गतो दशगुणात् पदं भूपरिधिर्भवेत्। पुनः एक बारं कि योजनानि शतानष्टौ भूकरणौ द्विगुणानि तु तद्वर्गतो दशगुणात् पदं भूपरिधिर्भवेत्। समीचीनमेव। तो इत्यस्मिन् प्रकारेण भूपरिधि ज्ञानं भविष्यति। समीचीनं। भूपरिधि विषये अग्रे कि ग्रहाणां किं नाम प्रागगतित्वम्। ठीक है, तो ग्रहाणां किं नाम्ने प्रागगतित्वम्। समीचीनम्। गगने असंख्याः दीप्तिमन्तः पिण्डाः दृश्यन्ते, येषां विषये सृष्ट्यारम्भकालादेव मानवाः दत्तावधानं सन्ति। गगने असंख्य दीप्तमन्तः पिण्डाः दृश्यन्ते, येषां विषये सृष्ट्यारम्भकालादेव मानवाः दत्तावधानाः सन्ति। तेषु पिण्डेषु केचन ग्रहपिण्डा, केचन नक्षत्रपिण्डाश्च। तेषु पिण्डेषु केचन ग्रहपिण्डाः और केचन नक्षत्रपिण्डाः पिण्डाश्च। तत्र न क्षरति इति नक्षत्रम। ठीक है, इति व्युत्पन्ना यानि स्थिराणि तानि नक्षत्राणि, अर्थात गच्छति इति ग्रहः और न क्षरति इति नक्षत्रः। समीचीनम्। इत्यनया च ये गतिमन्तस्ते ग्रहपिण्डाः सन्ति। सैद्धान्तिक परिभाषायाः ग्रहस्य विश्वांशाः कृत्यांशाश्चलाः, परन्तु नक्षत्राणि सदैव कस्मिन्नेव राशौ तिष्ठितः। सदैव एकस्मिन्नेव राशौ तिष्ठितः, येन तेषां विश्वांशाः कृत्यांशाश्च स्थिराः। ग्रहाणां प्रागगतित्वं विषये अग्रे कि गोक्षा गजा रविगतिः शशिनो
गोक्षा गजा रविगति ससिनो भृगोस्वा पंचांगनयो अथ सडी लाब्ध उच्चभुक्ति राहोस्त्रयं कुससिनो सृजइन्दुरामा स्तार्कासिनो ज्ञचलकेन्द्र जवो अर्यहि क्षमा लिप्ताजिना विकलिकाश्च गुरो शरामखम शुक्रा शुक्रेन्द्रगति रद्रिगुणा सनेन्द्वे। एवमेव ग्रहाणं प्राग्गतित्वम् अनेक प्रकारेण उपस्थापितम्। अत्र अग्रे वयं सर्वे पश्यामः कालस्वरूपस्य मानः तो एवमेव वदामि कि कालाद् प्रसूतोऽयं विश्वः काल एव परिवर्धितः। कालात् प्रसूतोऽयं विश्वः काल एव परिवर्धितः प्रवाहितः परिचालितं च। कालाद् विहाय कोऽपि जगति क्षणमपि स्थातुं न शक्नोति। कालां विहाय कोऽपि जगति क्षणमपि स्थातुं न शक्नोति। कालसंख्याने धातो कर्तरि घ्ञ प्रत्ययेन निष्पद्यते अयं कालशब्दः। कालशब्दस्य निष्पत्ति का? तो कलसंख्याने धातुः कर्तरि घ्ञ प्रत्ययेन निष्पद्यते अयं कालशब्दः। येन अस्य कालयति गणयति अपि स्वरूपं सिद्ध्यति। कालयति गणयति अपि स्वरूपं सिद्ध्यति। तथा विधकालस्य ज्ञानाय ज्योतिषशास्त्रमेव शरणम्। एवं विधकालस्य ज्ञानाय ज्योतिषशास्त्रमेव शरणं, यतोहि ज्योतिषं कालविधानशास्त्रम् इति। समीचीनं। ज्योतिषं कालविधानशास्त्रम् इति कालश्रितानां यज्ञानां वेदविहितमार्गप्रवृत्तये। कालश्रितानां यज्ञानां वेदविहितमार्गप्रवृत्तये कालबोधजनकमिदं मध्यनीयमिति अध्ययने सति श्रुति उद्देश्यरहिता भवति। अत्र एवं जगति प्राचीनतमं वैदिकवाङ्मयम् अपि यज्ञादिषु कालविधायकत्वेन षडङ्गेष्वेनं प्रमाणभूतं नेत्रत्वेन चोपकल्पितम् अस्ति। समीचीनं। तो अग्रे कि पुराणादिष्वपि कालः कलयताम्यहम्। पुराणादिषु कालः कलयता हेयम्। समीचीनं। कालः कलयता। एवमेव पुराणादिष्वपि कालः कलयताम्यहम्। समीचीनं। स्वभगवान् एव कालः। स्वभगवान् एव कालः। कालः सृजाति भूतानि कालः संहरते प्रजा। पुराणादिषु वर्णनं प्राप्यते इत्यादीनां कालस्वरूपस्य वैशिष्ट्यं च दृश्यते। व्यवहारिकदृष्ट्या शास्त्रदृष्ट्या चैत अन्वितं कालस्य महत्त्वं दृष्ट्वैव ज्योतिषस्याद्य पुरुषेण महात्मना लगधेन वेदाङ्गज्योतिषे कालस्यैवाभिवादनं कृत्वा ग्रन्थारम्भं कृतोऽस्ति। तद्यथा पञ्चसंवत्सरमयं युगाध्यक्षं प्रजापतिं दिनत्वर्यनमाशाङ्गं प्रणमस्य शिरसा शुचि। प्रणम्य शिरसा कालम् अभिवाद्यः सरस्वतीं कालज्ञानं प्रवक्ष्यामि लगधस्य महात्मना। पञ्चसंवत्सरमयं युग अध्यक्षं प्रजापतिं दिनत्वर्यनमाशाङ्ग प्रणम्य शिरसा शुचिं। प्रणम्य शिरसा कालम् अभिवाद्य सरस्वतीं कालज्ञानं प्रवक्ष्यामि लगधस्य महात्मनः। तो ज्योतिष शास्त्रानुसारेण कालः द्विविधो। एकस्तु परमेश्वर स्वरूपः लोकानाम् अंतकृत लोकानाम् अंतकारको, अपरश्च
कलनात्मको अर्थात दिवस पक्ष मास वर्षादीनां मापकम् इति। द्विविधकालं लोकानाम् और अंत कारको परश्च कलनात्मको अर्थात दिवस मास पक्ष वर्षादीनां मापकम् इति। कलनात्मको अपि कालगणनायाः स्थूल सूक्ष्म भेदात् क्रमेण मूर्ता अमूर्त संज्ञा द्विविधात्मको भवति। यथोक्तं भगवता सूर्यसिद्धान्तेन उक्तं किं कि लोकानामन्तकृतकाल कालो अन्यः कलनात्मकः साद्विध सद्विध स्थूलसूक्ष्मत्वान् मूर्तश्चामूर्त उच्यते। प्राणादिकथितो मूर्तस्त्रुट्यादिमूर्तसंज्ञकः षड्भिर्प्राणिर्विना षड्भिः प्राणैर्विना णि स्यात् तत्षष्ट्या घटिका स्मृता। अमूर्त काल और एवं च मूर्त काल। तो प्राणादयोः कालाः मूर्त संज्ञास्त्रुट्यादयश्च सूक्ष्माः अमूर्त संज्ञकाः भवन्ति। किं तो प्राणादयोः कालाः प्राण अशु इत्युक्ते प्राणः तो मूर्त संज्ञास्त्रुट्यादयश्च सूक्ष्माः अमूर्त संज्ञकाः भवन्ति। अत्र कालस्य सूक्ष्मतमं मानं त्रुटिसंज्ञकम् अस्ति। अमूर्तकालस्य किम् तो अयम् इति सूक्ष्मत्वात् व्यवहारे अनर्हो भवति। अस्य ज्ञानं यन्त्रादिकं कृत्वा गणिते प्रयुज्ये विषयस्मिन् नारदेन प्रोक्तं कि सूच्या भिन्ने पद्मपत्रे त्रुटिरित्याभिधीयते तत्षष्ट्या लेक्षकं प्रोक्तं तत्षष्ट्या प्राण उच्यते। किम 6 प्राण बराबर 1 पल, 1 प्राण बराबर 60 लेक्षकाणी, 1 लेक्षकम बराबर 60 लव और 1 लव बराबर 60 रेणु और 1 रेणु बराबर 60 त्रुटि और 1 त्रुटि बराबर पद्मपत्र भेदन कालः। 1 त्रुटि इत्युक्ते पद्मपत्र भेदन कालः। तो 6 प्राणाः 1 पलम बराबर 24 सेकेंड, 1 प्राण 60 लेक्षकाणी बराबर 4 सेकेंड और 1 लेक्षकम 60 लव बराबर 1/15 सेकेंड और 1 लव बराबर 60 रेणु में 1/900 सेकेंड और 1 रेणु बराबर 60 त्रुटि मतलब 1/54,000 सेकेंड और 1 त्रुटि बराबर पद्मपत्र भेदन काल मतलब 32,40,000 सेकेंड। इतना भाग 1 सेकेंड का इतना भाग भैया असंभव, गणनाम असंभवमेव। किंतु अमूर्तकाल विषये पुराणेषु मतान्तराणि अपि दृश्यते। तो मूर्तकाल अमूर्तकाल एवमेव अस्ति। अन्ये च वयं सर्वे जानीमः कालमानं। काल किं नाम कालमानं तो मूर्तकाल विषये कुत्रापि विभेदो नास्ति। पूर्वाचार्यैः सिद्धान्तग्रन्थेषु कालगणनार्थं 9 विधं कालमानं स्वीक्रियते। यथोक्तं सूर्यसिद्धान्ते कि ब्राह्मं दिव्यं तथा पैत्रं प्रजापतिर्गुरुस्तथा। ब्राह्मं दिव्यं तथा पैत्रं प्रजापत्यं च गौरवं सौरं च सामनं चान्द्र आर्षमानानि वै नव। एकोऽपि पुनरपि ब्राह्मं दिव्यं तथा पैत्रं प्रजापतिश्च गौरवं प्रजापत्यं च गौरवं सौरं च सामनं चान्द्र अर्षमानानि वै नव। तो ब्राह्म दिव्य पैत्र प्रजापत्य गौरव अर्थात बृहस्पत्यमान सौर सामन चंद्र आर्ष चेति। आर्ष मतलब नक्षत्रमान 9 विधकालमानानि सन्ति। एतेषां संक्षेपेण पृथक पृथक परिचयो अत्र उपस्थाप्यते। तर्हि किं नाम नक्षत्रमानं तो भ वा सरस्तु भभ्रमः। भ वा सरस्तु भभ्रमः इति भास्करोक्तया प्रवह वायुना प्रेरितगत्याः नक्षत्रमण्डलस्यैकं परिभ्रमणं नक्षत्रदिनं भवति। समीचीनं नक्षत्रदिनं भवति। नक्षत्रमध्यमाः सौरमध्याह्नात् 4 मिनट मितं पूर्वं सिद्ध्यति। क्षेत्रेण
तो क्षेत्रस्य आवश्यकता नहीं। चांद्रमानं किं नाम चांद्रमानं, तो चंद्र संबंधी नाम चांद्रमानम् इति। एतद् सूर्यचंद्रमसोर्गत्यन्तरस्य 12 अंशमितं सिद्ध्यति, यतोहि दर्शः सूर्येन्दुसंगमः। और इतोपि परिभाषा की रविन्दोः युतिर शनियुतिर यावद् अन्यविधोर्मासः चांद्रमासः एवमेव कि मासस्य त्रिंशदशस्तु चंद्राहस्तिथि संज्ञकः। ठीक है। और काले न ये नैति पुनः ससीम क्रमान भचक्रम विवरेण गत्यो मासम सचंद्रो अंकयमा कुरामा पूर्णे स्वस्थ कुदिन प्रमाण। सौरमानं किं नाम सौर्यमानं, तो सूर्य संबंधी मानं सौरमानं कथ्यते। रवेश्चक्रभोगो अर्कवर्षं प्रदिष्टं संक्रांत्याः सौरवर्षम् उच्यते। एवमेव अर्थात सूर्यः यावता कालेन क्रांतिवृत्ते मेषादितो मीनानां गच्छति तदेव सौरवर्षम् इति। सूर्यः यावत् कालेन क्रांतिवृत्ते मेषादितो मीनान्त गच्छति तदेव सौरवर्षम् इति। वर्षे 12 मासचक्रे 12 राशयश्च भवन्ति, अतः राशिभोगकालः सौरमासो अशभोगकालश्च सौरदिवसः सिद्ध्यति। आधुनिकदृष्ट्या भुवश्चक्रभ्रमणकालः सौरवर्षम् इति। तस्य सौरवर्षस्य मानम् अनुदिनं क्षयत्वं गच्छति। अग्रे श्रावणमानं, तो उदयाद उदयांतरम ईनो द्वयान्तरम तदर्घ श्रावणम दिनम। और उदयाद उदयम भानु तद श्रावणम प्रकृतिदम तदेव मेदिनी दिनम। तो भास्करोक्तम श्रावण दिन परिभाषया उदयाद उदयम भानु श्रावणम तत्प्रकृतितम इति। समीचीनम। अत्र तु श्लोकेन स्पष्टः जायते कि पंचांगरामास्तिथयः खरामा सार्धद्विदस्रा कुदिनाद्यब्दे अस्यार्कमासौ अर्कलवः प्रतिष्ठा 30 दिन श्रावणमास एव। पितृमानं तो विधोर्मास एतच्च पैत्रं द्विरात्रम् इति। तो चंद्रमासात्मकं पितॄणाम् अहोरात्रं भवति। समीचीनं। यतोहि पुराणोक्त पितॄणां निवासस्थानं चंद्रगोलपृष्ठोपरि भवति, अतएव ते दर्शान्तरकालिकं सूर्यहस्वमध्ये पश्यन्ति, येन तदा तेषां मध्याह्ने कृष्णपक्षे दले दिवसमारभ्य शुक्लपक्षे दले रात्यारम्भ्य पूर्णिमान्तकाले च मध्यरात्रि सिद्ध्यति। यथोक्ते सूर्यसिद्धान्ते अयं श्लोकः कि 30 तिथिभिर्मासे चंद्रः पित्रमेहं स्मृतं निशा च मासपक्षान्तो तयोर्मध्ये विभागतः। दिव्यमानः अर्थात देव संबंधी नाम दिव्यमानम अस्य अपरनाम दैवनामापि विद्यते। सूर्यस्य 12 राशिभोगकालैः सौराब्दो भवति, तो देवासुराणाम् अहोरात्रसंज्ञकम् इति। यथोक्त रवेश्चक्रभोगो अर्कवर्षं प्रतिष्ठं द्विरात्रं च देवा असुराणां तदैव। गौरवमानं तो अस्य अपरनाम गुरुमानं जैवमानं बार्हस्पत्यमानानि विद्यते। मध्यमगत्याः भवोगेन गुरो गौरवर्वत्सराः वसिष्ठवचनात् बृहस्पतेर्मध्यम राशिभोगात् संवत्सरः संगीता वदन्ति। प्रजापत्यमानं प्रजापत्यमाने इत्युक्तं कि मनवन्तरव्यवस्थाश्च प्रजापत्यमुदाहृतं न तत्र दुनिशोर्भेदं। दिनरात्रि एव भेदः नास्ति। तो मनवंतर व्यवस्था च प्रजापत्यमानं कथिता है कि युगानां सप्ततिसैका मनवंतरमिह उच्यते इति परिभाषायाः एक सप्तति महायुगैः मनुर्भवति एकतुल्यमेव प्रजापत्यमानं सादिति। अस्मिन् देवादिमानवतं दीनरात्र्यो विभागः नास्ति। कल्पे 14 मनवः भवन्ति, येषु वर्तमानकल्पे स्वयंभू स्वरोचिष उत्तमजः तामस रैवत चाक्षुषैषीति षड्मनवः व्यतीताः। सम्प्रति सप्तमो वैवस्वत नाम मनुः प्रचलति। वैवस्वतो नाम प्रचलति इदानीं समय समीचीनमेव। और अन्ते ब्रह्ममानं तो सहस्र संख्या महायुगैः कल्पः सिद्ध्यति। सहस्रयुगैः कल्पमानः सिद्ध्यति। शैवकल्पः ब्राह्मणो दिनमेकं। शैवकल्पो ब्राह्मणो मानं
ब्राह्मणो दिनमेकं तावद्देव प्रमाणिकाः तस्य रात्रिपि अपि अतो कल्पद्वयात्मकं ब्राह्मणो अहोरात्रमिति। कल्पद्वयात्मकं ब्राह्मणो अहोरात्रमिति स्याद्युगानां सहस्रं दिनं वेदश सोऽपि कल्पो द्विरात्रं तु कल्पद्वयम्। द्वयकल्पम तो एष कल्पस्तु 43 एष कल्पस्तु तद्वयं दुनिशं धातुः पूर्वोक्त परिभाषया शतवर्षस्मृतं कार्यं महाकल्पा विधम तथा। श्वेतवाराह कल्पे इदानीं समये प्रचलति। ब्रह्मा आयुषो अर्धं गतं परार्धे च 14 मनुषु षड्मनवः अग्रिमस्य मनोः 27 युगानि अग्रिम महायुगस्य च कृतत्रेता द्वापरयुगानि गतानि कलियुगं च प्रचलति यस्मिन् कल्पादितः 97 अधिक 100 वर्षाणि तदंतरा षभीष्टशकवर्षाणि गतानि। ब्रह्मादि सोपपत्ति अस्मिन्नेव ग्रंथे अहोरात्र व्यवस्था प्रबंधे लिखितम् अस्ति। कालमाना अनुपयोगः कि चतुर्भिर्व्यवहारो अत्र सौरचंद्र आर्चशावनैः बार्हस्पत्येन षष्ट्यब्दं ज्ञेयं नान्यस्तु नित्यशः। चतुर्भिमानैः मानवानां व्यवहारदर्शनात् ज्ञेयं विमिश्रं तु मनुष्यमानम् इति भास्करेण शिरोमणौ प्रोक्तमस्ति। प्रसंगे अस्मिन् दिनरात्योर्मानं संक्रांति अयन विषुव ऋतु वर्षयुगादीनां सौरमानेन मासाः तिथयश्च चंद्रमानेन दिनमासा वर्षेशानां ज्ञानं ग्रहाणां मध्यमा गतिः व्रतोपवास चिकित्सा सूतिकादिषु दिवसस्य निर्धारणं श्रावणमानेन घटिकादिश्च नक्षत्रमानेन सिद्ध्यति। एवमेव वर्षा अयन ऋतुयुगपूर्वकम् अत्र सौरान् मासस्तथा च तिथयस् तुहिनांशुमानात् यत् कृक्षसूतक चिकित्सा वशराद्यं तत् श्रावणाश्च घटिकादि क आर्चमानात्। एवं भारतीय ज्योतिष शास्त्रे सुव्यवस्थित रूपेण वैज्ञानिक काल व्यवस्था प्रतिपादितोऽस्ति। अस्मिन् त्रुट्यादितो प्रलयान्तकाल कल्पान्तः कालगणना दृश्यते। अत्र कुत्रापि एतादृशं सूक्ष्म प्राचीनतम कालज्ञानं नोपलभ्यते। अतः कृतज्ञताया वयं स्वपूर्वजानां यैतैर्तादृशानां ज्ञानं प्रबद्धं प्रदितम् इति। अत्र तु नवविधकालमानं प्रतिपाद्यतां कि कथं जानीमः कथं कथ्यते किं किं नाम नवविधकालमानानि मध्ये किं किम् आयाति कः कः दिनुषुर्भेदम् अस्ति वा नास्ति इति मया प्रतिपादितम्। अहं चिन्तयामि कि भवतां सर्वेषां कृते अयं विचारः अयं प्रमाणः लाभार्थं भवितुमर्हति इति मया चिन्तनं करोमि। अग्रे अन्यानि व्यवस्थानि अन्यानि विषयानि भवतां समक्षे प्रदर्शितोऽस्मि। तत्र नमो नमः। पुनर्मिलामः।